नवदशं विश्व संस्कृत सम्मेलनं ह्यः अर्थात् बृहस्पतिवासरे नेपालदेशे समारब्धम्। जून मासस्य 26 दिनाङ्कात् समारब्धम् एतत् विश्व संस्कृत सम्मेलनं जून मासस्य 30 दिनाङ्कं यावत् नेपालदेशस्य राजधान्यां काठमाण्डु इत्यत्र प्रवर्तित। एतस्मिन् हि सम्मेलने भारतं समेत्य विभिन्नेभ्यः देशेभ्यः संस्कृतविद्वांसः सहभागितां कुर्वन्ति। तावत् नेपालदेशस्य राष्ट्रपतिः रामचन्द्रपौडेलः सम्मेलनस्य उद्घाटनसत्रे मुख्य अतिथिरूपेण समुपस्थितः आसीत्। स्वीयोद्बोधनक्रमे असौ संस्कृतश्लोकान् उद्धरन् नेपालदेशेन सह संस्कृतशास्त्राणां सम्बन्धं ख्यापितवान्। नेपाल संस्कृतको उद्गम भूमि मात्र होइन, उर्वरा भूमि हो भन्ने कुरा सिद्ध हुन्छ। नेपाल प्राचीन कालदेखि नै ऋषि महर्षिहरूको जन्मभूमि, तपोभूमि, यज्ञभूमि, साधना भूमि रहँदै आएको छ। महर्षि याज्ञवल्क्यले यसै पावन भूमिमा शुक्ल यजुर्वेदका मन्त्रहरूको दर्शन पाएका थिए भने स्कन्द पुराण हिमवत खण्डमा नेपालका विषयमा यस्तो भनिएको पाइन्छ: कृते सत्यवती त्रेगेया त्रेतायां च तपोवनम द्वापरे मुक्तिसोपानम कालौ नेपालिकापुरी। तत्रैव नेपालदेशस्य संस्कृतिमन्त्री बद्रीप्रसादपाण्डेयः अपि संस्कृतभाषया स्ववक्तव्यम् उद्घाटनसत्रे प्रस्तुतवान्। असौ उक्तवान् यत् नेपालभूमिः संस्कृतभूमिः अस्ति। वेदध्वनिः अधुना अपि तत्र श्रोतुं शक्या इति। अत्र विद्यमानं सर्वमपि पवन, पर्वत, नदी, हिमालयादि भौगोलिकं वातावरणं साधकानां तपस्विनां महर्षिणां च ज्ञानाधाराभिः परिसिञ्चितम् अनुप्राणितं च विद्यते। तत्र अधुनापि वैदिकमन्त्राणां गुञ्जनं श्रोतुं शक्यते। पशुपतेः पूजाविधौ, लुम्बिन्याः बोधिज्ञानविस्तारपद्धतौ, गण्डक्या शालग्रामदर्शनतः जनकजानक्योः तत्त्वज्ञानपर्यन्तं च भवद्भिः अत्र नेपालदेशे अधुनापि वैदिकसंस्कारस्य विविधसंस्कृतीनां च दिव्यानुभूतिः प्राप्तुं शक्यते इति मे विचारः। एतस्मिन्नेव क्रमे केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर श्रीनिवास वर्खेडिः आगतान् सर्वान् अपि विदुषः प्रति अभिनन्दनं स्वागतं च कृतवान्। आषाढमासे च आयोज्यमाने एतस्मिन् सम्मेलनविशेषे सः स्वकथनम् उपस्थापितवान्। आषाढस्य प्रथमदिवसः। अद्यैव खलु कविकुलगुरुः कालिदासः समुत्पन्नः। मेघान् दृष्ट्वा स च सन्देशं प्रेषयितुम् ऐच्छत्। मेघसन्देशः समायातः। रामगिरितः हिमालयं प्रति सन्देशः समायातः। अधुना हिमालयात् समग्रं विश्वं प्रति मेघसन्देशः गच्छति अस्य संस्कृतविश्वसम्मेलनस्य मुखात्। तावत् नेपालदेशस्य राजधान्याः काठमाण्डुतः विश्वसंस्कृतसम्मेलनस्य सन्दर्भे सविस्तृतं वर्णनं कर्तुम् अस्माकं वार्ताहरः डॉक्टर नारायणदत्तमिश्रः अस्माभिः सह अत्र युक्तः अस्ति। स्वागतं नारायणदत्त। सर्वप्रथमं तु ज्ञापयतु कीदृशं वातावरणं तत्र अस्ति। नाम विविधदेशानां संस्कृतज्ञाः तत्र एकत्रिताः सन्ति, समवेताः सन्ति। प्रतिभागिषु कथं तत्र उत्साहः दृष्टिं गतः? नमस्कारः गवीश। अत्र येपि संस्कृतप्रेमिणः सन्ति तेभ्यः समेभ्यः अपि मम नमः। अहं तावत् ज्ञापयितुकामः यथा भवता पृष्टं यत् अत्र कीदृशं वातावरणमस्ति। नाम अत्र संस्कृतमयं वातावरणमस्ति, यतोहि 19 विश्वसंस्कृतसम्मेलनं साम्प्रतं समायोज्यमानमस्ति। भवन्तः अथ येपि संस्कृतज्ञाः सन्ति, ये संस्कृतानुरागिणः सन्ति, ते सर्वे जानन्ति यत् विश्वसंस्कृतसम्मेलनस्य किं माहात्म्यं भवति। प्रायशः वर्षत्रयात् पश्चादेव एतस्य विशिष्टस्य संस्कृत
वस्तुतः संस्कृतक्षेत्रमेतत् पौराणिकदेशः नेपालदेशः औपनिषत् यथा तत्र नारायणदत्तः संसूचयन् अस्ति यत् नेपालदेशस्य राजधान्यां काठमाण्डु इत्यत्र विश्वसंस्कृतसम्मेलने वस्तुतः संस्कृतवातावरणं तत्र दृश्यमानमस्ति। यतः नानादेशेभ्यः तत्र संस्कृतज्ञाः आचार्याः शोधच्छात्राः तत्र सम्मेलनार्थम् उपस्थिताः सन्ति। एतस्मिन्नेव विषये असौ एतदपि विज्ञापयन् अस्ति यत् नाम नेपालदेशे विशेषरूपेण यतः नेपालदेशः संस्कृतसंस्कृत्योः सम्पूरकः विशेषरूपेण नाम पुरस्कर्तुम् अग्रिमः देशः अस्ति, तादृशे देशे अत्र विश्वसंस्कृतसम्मेलनं नाम अभूतपूर्वमेव किञ्चित् क्रियमाणमस्ति, प्रवर्तमानमस्ति। अस्तु नारायणदत्तमिश्र, धन्यवादाः तत्र भवते। इरान् इस्रायेल् देशयोः मध्ये संघर्षविरामानन्तरं खामेनेई इत्येतस्य देशस्य नाम्ना सन्देशः